अस्तु, इदानीं कक्षायाः आरम्भः भवतु। कस्य इदानीम् अवकाशः? कोऽपि वदति वा कस्य स्यादिति? सन्देशं मध्ये अहं न पृष्टवान्, परन्तु कोऽपि वक्तुम् इच्छन्ति चेत् कृपया तद् पदविभागः सन्धिविषये प्रयत्नं कर्तुं शक्यते। कस्यापि सिद्धता अस्ति वा? अस्तु, अहमेव वदिष्यामि। क्षुत् क्षामः अपि, तत्र चिन्तयन्तु। क्षुत् क्षामः अकारस्य विसर्गस्य, अकारविसर्गस्य अकारः परे तद् किं भवति? तद् उकारं प्राप्नोति। अकारविसर्गस्य अकारः एव चेत् तद् उकारं प्राप्नोति। सत्यं, विसर्गः उकारः भवति, परन्तु तत्र क्षुत्क्षामः इति शब्दः अस्ति एव किल। अतः तत् किं भवति? अकार विसर्गः आसीत्, विसर्गः इदानीम् उकारं प्राप्तवान् अस्ति, अतः अकारस्य उकारः परे तद् ओकारं प्राप्नोति। अग्रे पुनः अकारः अस्ति किल इति कारणेन ओकारस्य अकारः परे तत् किं भवति? पुनः अवग्रहं प्राप्नोति। एतस्य अवग्रहः इति शब्दः। कुत्र गतम्? महोदय, अन्येकवारं वदतु महोदय। वदिष्यामि। इदानीं एतस्मिन् विषये पश्यन्तु, चिन्तयन्तु च। अत्र एतस्य अकारः अस्ति क्षुत्क्षामः इत्यत्र। एकं क्षणं, तत् फैल् एव उद्घाटयिष्यामि। एकं क्षणं, अत्र अस्ति अमरकोशः न, नीतिशतकम्। एकं क्षणम्, उद्घाट्यमाना अस्ति सञ्चिका। उद्घाटिता। दृश्यते वा इदानीम्? आं महोदय। अस्तु, इदानीम् अकारविसर्गस्य किम् अभवत्? किं करणीयं? तत्र उपरि फाण्ट् किम् अस्ति महोदय? फाण्ट् देवनागरी, निर्मला UI समीचीनमेव अस्ति। निर्मला UI इति। किमपि अस्ति त्यजतु, पश्यामः। तत्र उपसर्गः अस्ति। अत्र कर्सर् स्थापितः चेत् अत्र दृश्यते।
अस्तु किमपि न भवति च भवतु तद्वदिष्यामि महोदय अकारविसर्ग तत्र यदा यत्र विलिखति इति लिखितमस्ति तस्मिन् एव नैव। पङ्क्तौ मास्तु तद् न शक्यते किमपि व्यत्यासः जातः अस्तु अग्रे चिन्तयामः एतस्य श्लोकस्य विषये पुनः चिन्तयामः अकारविसर्गस्य पुनः अकारः एव भवति चेत् तत् किं भवति तत् अकारः तद्विसर्गः उकारं प्राप्नोति पुनः वदामि अकारविसर्गस्य अकारः परे सः विसर्गः उकारत्वं प्राप्नोति तद् केचन विसर्ग उत्वा इति वदन्ति तदा किं भवति अकारस्य पुनः उकारः अस्ति इति कारणेन तत्र गुणसन्धिः भवति अकारस्य उकारः परे किं भवति गुणसन्धौ ओकार ओकारः भवति ओकारस्य पुनः अग्रे उकारः भवति चेत् तत्र किं भवति पूर्वरूपसन्धिः भवति सम्यक् अतः अत्र एतस्मिन् तु सन्धित्रयं वर्तते इत्येव विशेषः अस्माभिः यत्र यत्र एतादृशः अवग्रहः दृश्यते तत्र तत्र अस्माभिः किञ्चिदिव ध्यानं दातव्यं कथमत्र आकारः आगतः इति अस्माभिः चिन्तनीयः विशेषतया चिन्तनीयं चेत् अस्मिन् श्लोके बहुत्र तथा दृश्यते इति कारणेन अस्माकं सुखं क्षुत्क्षामः अपि तत् किं भवति क्षुत्क्षाम उकारः पुनः अपि अकारस्य उकारः परे तद् ओकारः भवति अतः क्षुत्क्षामो अपि इति भवति ओकारस्य अकारः परे अकारस्य स्थाने अवग्रहः भवति अवग्रहः इत्यत्र पुनः चिन्तनीयं चेत् अकारः इत्येव भवति अतः कृत्वा अस्माभिः ज्ञातव्यः यत् अस्य सन्धेः नाम एव विसर्ग उकारादेशः इति तर्हि प्रश्नः उद्भवति एवं अन्येपि भवितुमर्हति वा केवलम् अकारस्य अकारः परे केवलं विसर्गसन्धिः वा इत्युक्ते तथा नास्ति इतोपि अन्येपि सन्ति तथा नियमाः तद् काले काले वदामः तत्र तस्मिन् विषये चिन्ता मास्तु इदानीं चिन्तयामश्चेत् क्षुत्क्षामः अपि इति तत्र प्रथमः विचारः अर्थं तु पुनः अग्रे कदाचित् पश्यामः आगतः अकार विसर्गस्य अकारः परे एतत् किं भवति अकारस्य उकारं भवति तस्य पुरतः पुनः अकारः एव भवति अकारस्य उकारः किं भवति इत्यत्र ओकारः इति भवति ओकारस्य पुनः अकारः एव तत्पुरतः किं भवति इत्यत्र ओकारस्य अवग्रहः इति एवं भवति अस्य सन्धेः नाम किं विसर्ग उकारादेशः अत्र किञ्चिदिव ध्यानं ददातु कृपया सर्वेपि ध्यानं ददातु वा अह इति शब्दः विसर्गः यः भवति तत् प्रथमम् उकारत्वं प्राप्नोति इत्युक्ते अयं विसर्गसन्धिः प्रथमः द्वितीयं नाम विसर्गस्य परिवर्तनम् अभूत् तृतीयं नाम परिवर्तितस्थाने उकारः प्रविष्टः अग्रिमः विचारः नाम गुणसन्धिः तु वर्णयोः संयोगः नाम द्वौ वर्णौ अथवा वर्णयोः एकत्रागमनं तत् किमपि नूतनं
नूतनस्य अक्षरस्य उत्पत्तिहेतुः भवति। अतः तत् ओकारं प्राप्नोति। ओकारस्य पुनः अकारे सति अकारः परे सति अकारस्य अत्र परिवर्तनं तत् अवर्गं प्राप्नोति, अवग्रहं प्राप्नोति। इति एवं विसर्ग उकारादेशः गुणसन्धिः तथैव पूर्वरूपसन्धयश्च। एकस्मिन् शब्दे सन्धित्रयम्। कथमस्ति संस्कृतम् एकवारं चिन्तयन्तु। अग्रिमः जराकृशोऽपि। अत्र कोऽपि सन्धिविभाजनं कृत्वा वदति वा? जराकृशः अपि। अत्र कयोः सम्बन्धः? अत्र कृशः इति शब्दः अस्ति, येन साकम् अकारः भवति। अत्र पुनः कृशः इति शब्दस्य जस्वसन्धि। आहा, तथा वा? नूतनः विचारः ज्ञातः। कथं वदति जस्वसन्धिः अत्र? पूर्णिमा। जस्वसन्धिः कथं भवति? पूर्णिमा। न्यू एंट्री, न्यू एंट्री। टुडे ओनली एंट्री। Oh, today only. श अकारः पुनः विसर्गः तस्य पुनः अकारः। अत्र किं भवति तर्हि? पुनः अकारस्य तथैव तिष्ठति। अकारस्य अकारविसर्गः किं भवति? अकारः तथैव उकारं प्राप्नोति। तत्पुरतः पुनः अकारः भवति। किं भवति तर्हि? किञ्चिदिव शो कुर्मः। च इति भवति, अस्य पुरतः ओ इति भवति, तत्पुरतः पुनः अ इति भवति। ओ योजनेन किं भवति? उक्तं किल, शो कुर्मः इति। शो इति भवति, तत्पुरतः अकारः। अग्रे किं भवति तर्हि? शो जराकृशोऽपि इति एवं। यथा गणिते स्टेप बाय स्टेप इति कथयामः किल, तथैव अत्रापि तथा कर्तुं शक्यते। प्रत्येकस्यापि नियमाः सन्ति। अत्र एकवारं वयं नियमान् यदा जानीमः तदा प्रत्येकस्यापि एतेन सूत्रेण एतेन सूत्रेण एतेन सूत्रेण ये सम्यक्तया मैथमेटिक्स् जानन्ति, प्रूव् कर्तुं सर्वमपि जानन्ति, तेषां कृते विचारः भवतु मनसि। वयं मैथमेटिक्स् मध्ये सर्वमपि साल्व् कुर्मः किल, प्रूफ् दद्मः किल इति कथयन्ति किल। सः क्रमः कुतः आगतः इत्युक्ते अयं क्रमः। एवं क्रमेण प्रत्येकस्यापि नियमाः सन्ति, प्रत्येकस्यापि सूत्रमस्ति। पाणिनेः अष्टाध्याय्याम् आहत्य 400 सूत्राणि सन्ति। प्रत्येकस्यापि शब्दस्य निष्पत्तौ तादृशानां बहूनां सूत्राणां प्रयोजनं प्रयोगश्च भवति। ये वैयाकरणाः सन्ति, व्याकरणं सम्यक्तया अध्ययनं कुर्वन्ति, अध्ययनं कृतवन्तः सन्ति, ते सर्वेपि एतत् स्टेप् कृते इदं सूत्रम् एतत् एवं भवितुमर्हति, केन एतेन सूत्रेण अथवा एतैः सूत्रैः इति ते प्रूफ् दर्शयन्ति। इत्युक्ते एवं कृते सति व्याकरणमपि गणितसम्बद्धमेव भवति किल, अस्ति किल, अथवा गणितमपि व्याकरणसम्बद्धं किल। अस्तु, अग्रे गच्छामः। शिथिलप्रायोऽपि, अयमेव नियमः, शिथिलप्रायः अपि।
अत्र आपन्नोपि इत्यस्ति, अत्रापि अवग्रहः आवश्यकः वा इति मम भासः। शिथिलप्रायोऽपि कष्टां दशाम् आपन्नोपि इति तत्र शब्दः। कष्टां दशाम् आपन्नोपि, दशामापन्नोपि इत्यत्रापि पुनः अस्माकम् अवग्रहः भवेत्। अत्र अन्यस्यां भाषायां योजयिष्यामि, भवन्तः कृपया चिन्तयन्तु। विपन्न दीधितिरपि, अत्र पश्यन्तु किं पुनः, एकं क्षणम्, अत्र शब्दः अस्ति दीधितिः। एतस्य अपि इति शब्दस्य प्रयोगः इत्युक्ते अत्र किं भवति? अत्र पश्यन्तु, अन्तिमम् अक्षरं पुनः स्वीकुर्वन्तु। अस्य इकारस्य विसर्गस्य अकारः परः अस्ति। तर्हि तत्र किं दत्तमस्ति उत्तरे? दीधितिरपि इति दत्तमस्ति। तर्हि किं भवति? दी र् अकारः इत्यस्य किं भवति? तिरपि इति भवति। अतः शब्दः कः भवति अत्र पुनः? विपन्न दीधि तिरपि इत्युक्ते अकार विसर्गस्य अकारः परे विसर्गः उकारं प्राप्नोति। अकार विसर्गस्य इकार विसर्गस्य अथवा अरहित अकाररहित अन्यस्य प्रायः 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 अंडरलाइन करोतु। अत्र इकारः अस्ति इति कारणेन अकाररहितमिति वदन्नस्मि। मातुः इव, मातुरिव, अकाररहित अथवा अकार विहाय, अकारं विहाय अन्य विसर्गाणां पुरतः स्वरः प्रयुक्तः चेत् विसर्गः रकारं प्राप्नोति। दीधितिः अपि दीधितिरपि। अत्र कोऽपि सन्देहः यस्य कस्यापि वा कृपया अस्ति चेत् कृपया सूचयतु। अस्ति वा कस्यापि सन्देहः अत्र? नास्ति चेत् अग्रे गच्छामः। अस्तु, इदानीं अस्माभिः ज्ञातव्यं यत् अत्र एतस्यैव विसर्गसन्धेः रूपद्वयं दृष्टमस्ति। नाम एकन्तु विसर्ग उकारादेशः, अपरं तु किमस्ति अत्र? विसर्ग इकारादेशः, विसर्गस्य रकारादेशः, यस्य अपरमपि नाम अस्ति विसर्गरेफः इति, महाप्राणफकारः। अस्माकं दौर्भाग्यं वा सौभाग्यं वा क्वचित् अन्यप्रदेशेभ्यः आगतेभ्यः जनेभ्यः फकारस्य फकारः इति उच्यते। तद् दोषाय इति वयं जानीमः, परन्तु ते न जानन्ति वयमपि तेषां दोषमेव वदन्तः स्मः। तत् दोषाय भवति चिन्तयामः। किं नाम? वयं जानीमः, मया पूर्वम् उक्तमस्ति इति मन्ये, नेवर् टेक् एन् आशीर्वाद
by an Assami Brahmin इति कश्चन प्रसिद्धा सूक्तिः। किमर्थम् इत्युक्ते तस्य हकारस्य स्थाने सकारस्य स्थाने शकारस्य स्थाने वा हकारः भवति। शतायुभव इत्यस्मिन् स्थाने सः हतायुभव इति वदति। अर्थः कः अभूत्? भवतः आयुः हतं भवेत् इति तत्र अर्थः भवति। कोऽपि आशीर्वादं तादृशं प्राप्नोति वा? आदಷ್ಟು ಬೇಗ ನಿಮ್ಮ ಕರೋನಾ ಬರಲಿ इति कोऽपि आशीर्वादं करोति वा? नैव। किमर्थम् अस्य उद्देशः अत्र एतस्य प्रयोजनम् इत्युक्ते फलम् इत्यस्य अनेके जनाः तावत् फलम् इति कथयन्ति। तत् अयुक्तप्रयोगः, अशुद्धप्रयोगः, तथा न करणीयः। अतः अस्यापि सन्धेः नाम विसर्गरेफादेशः। अस्माभिः तस्मिन् विषये स्पष्टता भवतु। एलिफेंट इति आङ्ग्लभाषायां चलेत्, परन्तु यदा वयं संस्कृतभाषायां लिखामः तदा तद् एलिफेंट इत्येव भवति। एलिफेंट इति वयं वदामः। PH इति तत्र फ इति भवति। फलम् इत्यत्र पुनः फ इति वयं तस्यामेव भाषायां कुतः वदामः? वयम् अलेक्साण्डर् विषये जानीमः इति मन्ये। तेषां ग्रीक् जनानां किं भवति? यदि कस्यचित् शब्दस्य सकारेण आरम्भः चेत् ते सकारेण तस्य शब्दस्य उच्चारणं कर्तुं न अर्हन्ति, न शक्नुवन्ति च। अतः ते किं कुर्वन्ति? तदक्षरम् अन्ते स्थापयन्ति। अतः सिन्धु इति या नदी आसीत् तत् किमभूत्? इन्दोस् इति अभवत्। तद्वयम् अद्यापि इण्डस् व्याली सिविलैसेशन् इत्येव कथयामः। दोषाय न। यदि वयं किमपि वा मनसि निधाय स्थापयामश्चेत् आङ्ग्लभाषायां विद्यमानानां सर्वेषामपि शब्दानां यथा तेषां वचनं, यथा तेषाम् उच्चारः तदेव कुर्मः चेत् अस्माकमेव हासः। कश्चन शब्दः अस्ति आङ्ग्लभाषायां LAMINA इति। तस्य किमिति वक्तव्यम् इत्युक्ते केषाञ्चन जनानां मुखेषु तत् लेमैना इति भवति। अन्येषां जनानां लैमिना इति भवति। अन्ये केचन अन्यत् किमपि लिनीना इत्यपि कथयन्ति। परन्तु तस्य कृते यदि ATION स्थापयामश्चेत् तद् लैमिनेशन् तद् लमैनेशन् किमर्थं न भवति? कोऽपि जानाति। लमीनेशन् किमर्थं न भवति? कोऽपि जानाति। एवं तत्र महान्तः दोषाः सन्ति। अस्माकं तु परिपूर्णमस्ति। अतः वयं परिपूर्णमेव पालयामः। इन्दोस् जनानां कृते ते नाम दत्तवन्तः। इण्डिया इति दत्त्वा अग्रे तद् इण्डिया इति ते कृतवन्तः। डकारं ते योजितवन्तः। लक्ष्मी इत्यस्याः ते लक्ष्मी क्ष इति वक्तुं ते न पारितवन्तः इति कारणेन ते किमपि लक्ष्मी इति कृतवन्तः। वयमपि अस्माकं भाषायां लकुमी इति कथयामः। तद् लाक्मे अभवत् इति केचन वदन्ति, परन्तु वयमपि लक्ष्मीं प्रति लाक्मी इति कथयामः चेत् दोषः किल सः? अत्र गणेशमहोदयस्य दत्ता इति नाम अस्ति। यदि तस्य DUTTA भवति चेत् गणेशदत्ता एव अस्माकं मनसि भवेत् किल? तत् किमर्थं दुट्टा इति न भवेत्? गणेश दुट्टा इति कथयामः चेत् तद् युक्तं वा? नैव। अतः फकारस्य फकारः एव भवतु। पुनः श्लोकं प्रति आगच्छामः, विलम्बः जातः भवति। विपन्नदीतिः अपि प्राणेषु गच्छत्सु अपि। प्राणेषु सप्तमी विभक्ति बहुवचनं, गच्छत्सु सप्तमी विभक्ति बहुवचनं पुनः अपि। तत्र यण् सन्धिः अस्ति। उकारस्य अकारः परे वकारः भवति। वकारः इति नाम इति शब्दप्रयोगेन मम केचन ज्येष्ठाः उक्तवन्तः, तद् हास्यं स्मरामि।
अस्माकं देशे न कस्यापि अत्र निन्दनं, केवलं हास्याय तावत्। अस्माकं देशे नाम भवति किमिति, मोहः न मोहन, मदः न किमिति भवति, मद न। परन्तु अन्य मतेषु किं भवति, मोहा मद उभयोरपि मेलनम्। अहं मद इत्येव तस्य नाम। अस्माकं कमल इति नाम भवति चेत् तत्र अकमल इति भवति नाम। एवं हास्याय पुनः अस्माकम् अजः इति नाम भवति। परन्तु यः मुम्बै मध्ये लब्धः किल दुष्टः जनः, तस्य नाम किम् आसीत्, सः अजमलः इति आसीत्। इत्युक्ते तेषां भाषा, अस्माकं न। दोषाय न, पुनः निन्दनं न कुर्वन् अस्मि अहम्। अद्य किमपि जातं महोदयस्य इति किमपि मा चिन्तयन्तु। अत्र वकारः प्राप्तः, वकार यूनिस्। अस्माकं तु किं भवति, अतिक्रमणप्रवेश, अक्रमप्रवेश इति। तत्र सः नाम एव अक्रम इत्येव नाम, वासीम अक्रम। तस्य नाम एव अक्रम इति स्थापितं। संस्कृतं चिन्तयतु, नाम क्रम विक्रम, विक्रम इति विशेषः, अक्रम इत्युक्ते दुष्टः इति। अत्र पुनः चिन्तयामश्चेत् गच्छत्सु अपि इति तत्र वकारप्राप्तिः कुतः नाम यण् सन्धेः नियमानुसारम्। अग्रे मत्त इभ इन्द्र विभिन्न कुंभ कवल ग्रास एक बद्ध स्पृहः भिन्न भिन्न शब्दाः सन्ति। मत्त इभ इत्यत्र गुणसन्धिः अस्ति, मत्तेभेन्द्र। मत्त इभ इत्यस्य पुनः इन्द्रशब्दस्य योगेन तत्रापि पुनः मत्तेभेन्द्र इति पुनः गुणसन्धिः। मत्तेभेन्द्र विभिन्न कुंभ कवल ग्रासैक ग्रास एक इत्यत्र पुनः वृद्धिसन्धिरस्ति। बद्धस्पृहः पुल्लिंग प्रथमाविभक्ति एकवचनं, किं नपुंसकलिंग प्रथमाविभक्ति एकवचनं, जीर्णं नपुंसकलिंग प्रथमाविभक्ति एकवचनं, पुनः तृणं द्वितीयाविभक्तिः वा प्रथमाविभक्तिः वा, अत्र उभयत्रापि द्वितीया इत्येव चिन्तयामः। तृणम् अत्ति, अत्ति इति शब्दः प्रथमपुरुषः एकवचनम् अद् धातोः लट्लकारे। अरे कथं जानीमः वयम् इत्युक्ते वयम् एतस्य प्रतिदिनं प्रयोगं कुर्मः। अत्र सर्वेपि जनाः भोजनसन्दर्भे अन्नं खादन्ति इति चिन्तयामि। मम वचनं कृपया स्वीकुर्वन्तु। लोके विद्यमानाः सर्वेपि जनाः प्रतिदिनमपि अन्नं खादन्ति। ये चपाती खादन्ति तेपि अन्नं खादन्ति। ये केवलं चपाती खादन्ति ते अपि केवलम् अन्नं खादन्ति। अरे किमभूत् अद्य भवतः इति कृपया मा चिन्तयन्तु। संस्कृतभाषायाम् अत्ति इत्युक्ते खादति इत्यर्थः। अन्नम् इत्युक्ते अत्ति इति अन्नं, तस्य विभिन्नं रूपम्। अतः चपाती अन्नं वा इत्युक्ते सत्यं, चपाती अन्नम्। अस्माभिः एतत् ज्ञातव्यं, संस्कृतस्य वैशिष्ट्यमेतत्। अत्ति इति अन्नम् इत्यत्र यद् वयं खादामः, यस्य अदनं वयं कुर्मः तदेव अन्नम्। तर्हि पिज़्ज़ा भवितुमर्हति वा इत्युक्ते यदि तत् खादितुं योग्यं तर्हि तदन्नम्। बर्गर् भवति वा इत्युक्ते तद् मनुष्येभ्यः शिष्टं चेत् तदवश्यम् अन्नम्। नो चेत् अन्ये प्राणिनः अवश्यं खादन्ति किल, कृमिकीटादयः। पर्णं मम गृहस्य पुरतः इदानीं दृश्यमानं वर्तते तावत्। किम् अत्यन्तं बृहद् मम गृहस्य पुरतः चम्पकवृक्षस्य वृक्षः अस्ति। चम्पकवृक्षस्य पर्णम् अन्नं वा इत्युक्ते सत्यम् अन्नं, मम कृते न तावदेव। अतः अत्ति इति अन्नम्। अत्ति इत्युक्ते खादति। किं जीर्णं तृणम् अत्ति इत्युक्ते खादति वा कः? मानमहताम् अग्रेसरः। मानमहतां षष्ठीविभक्ति बहुवचनम्। अग्रे सरति इति अग्रे सरः। केसरी इति तत्र शब्दः भवेत्। केसरी नाम
केसराः यस्य सन्ति इति केसरी इति एवम् एतस्य विशेषः। अत्र किञ्चिदिव अद्य व्याकरणं पुनः दृष्ट्वा श्लोकस्य अर्थम् अग्रिमां कक्ष्यां प्रति रक्षामः। अत्र मया उक्तं क्षुत्क्षामः इति शब्दः मया उक्तः। तत्र क्षुत्क्षामः इत्यत्र शब्दद्वयं वर्तते। क्षुत् नाम आहारस्य आवश्यकता। कन्नडभाषायां वयं हसिवु इति कथयामः किल, तथा क्षामः नाम पीडितः इति अस्मिन् अर्थे सामान्यतः इदानीं तथा स्वीकर्तुं शक्नुमः। तर्हि क्षुत्क्षामः इत्यस्य विग्रहं किं भवितुमर्हति? कोऽपि वा वक्तुं शक्नोति वा? क्षुत् क्षामः, क्षुधाक्षामः, अत्यन्तं समीचीनं। क्षुधा क्षामः। तर्हि क्षुधा इत्यस्य शब्दस्य प्रातिपदिकं किम्? क्षुत्। क्षुत्। आम्। अस्तु वा? एवं तस्य शब्दस्य दर्शनमात्रेणैव ओहो इदं पदम् अयं शब्दो वा अत्र प्रातिपदिकत्वेन तिष्ठति इति वयं वक्तुं शक्नुमः। द्वितीयः कश्चन शब्दः अस्ति जराकृशः। गतश्लोके वयं कृशधनं दृष्टवन्तः। अत्र दृश्यमानः शब्दः जराकृशः। जरा इत्युक्ते वयः, कृशः नाम वयं जानीमः पीनः। पीनः नाम सणकलु, सण्ण। अत्र जराकृशः इत्यस्य अर्थः किमस्ति नाम तस्य अधिकं वयः जातम्, अतः सः बहु क्षीणः अस्ति शरीरे। कस्मिन् विषये वदन्तः वयं स्मः? केसरिणः विषये, इत्युक्ते सिंहस्य विषये वदन्तः स्मः वयम्। इत्युक्ते जराकृशः इत्यत्र विग्रहः किं भवितुमर्हति? जराया कृशः। कोऽपि वक्तुं शक्नोति वा? जरया कृशः। जरया इति कथं जानीमः नाम स्त्रीलिङ्गस्य प्रातिपदिकं तथैव प्रथमाविभक्ति एकवचनरूपम् उभयोरपि रूपं समानम्। आकारान्तस्त्रीलिङ्गसीता शब्दः, तत्र सीतशब्दः इति नास्ति। तदेव पुल्लिङ्गमागच्छतु, अकारान्तपुल्लिङ्गराम शब्दः, राम इति तत्र प्रातिपदिकम्। अकारान्तनपुंसकलिङ्ग वन शब्दः, वन इति प्रातिपदिकम्। अतः अत्र स्त्रीलिङ्गस्य रूपं सामान्यतः प्रातिपदिकत्वमेव भवति। प्रथमाविभक्ति एकवचनरूपं सामान्यतः। मतिः इति शब्दस्य मति इति भवति, मतिः इति न भवति। अतः जरयाकृशः अपि। तृतीयः शिथिलप्रायः अपि। शिथिलः प्रायः, अतः शिथिले प्राये यस्य सः शिथिलप्रायः। कष्टां दशाम् आपन्नः अपि, तत्र सन्धिः अस्ति, त्यजतु। विपन्नदीधितिरपि, अत्र सन्धिः अस्ति यद्यपि किञ्चिदिव कष्टमस्ति, त्यजतु, अग्रे गच्छामः। प्राणेषु गच्छत्सु अपि, अत्र महान् कश्चन समासः अस्ति। मत्तेभेन्द्र विभिन्न कुम्भ कवलग्रासैकबद्धस्पृहः। अस्तु वा? किं जीर्णं तृणमत्तिमानमहताम् अग्रेसरः केसरी इत्यत्र मत्तेभेन्द्र इत्यस्य कृते मम पक्षतया एक लघु गृहकार्यं। गृहकार्यमिति वक्तुं कन्नडभाषायां किं वदामः? होम्वर्क्। अस्तु वा? किमस्ति? एतस्य सन्धीन् विच्छिद्य यदि शक्यते चेत् समासस्य विग्रहवाक्यानि कृत्वा, यथा
मया अत्र प्रदर्शितम् अत्र मया यथा प्रदर्शितमस्ति प्रत्येकमपि स्टेप् द्वारेण मया यथा क्रमं दर्शितमस्ति तथैव वयं प्रत्येकस्यापि मत्त इभ इन्द्र मत्तेभेन्द्र मत्त इभ इन्द्र मत्त इभ मत्तेभ मत्तेभ इन्द्र मत्तेभेन्द्र यदि तत्र सन्धिः अस्ति चेत् सन्धिं कुर्वन्तु यदि समासः भूत्वा पुनः सन्धिः भवति चेत् समासः अपि दर्शनीयः तथा किञ्चित् यतताम् इति मम चिन्तनं किं कर्तुं शक्नुवन्ति वा कर्तुं शक्यते वा येन केनापि वा अथवा सर्वैरपि किञ्चित् प्रयत्नं कुर्वन्तु यदि कष्टं भवति चेत् चिन्ता मास्तु कुर्मः महोदय अस्तु भवतु इदानीं कस्याः अपि प्रश्नः आसीत् कस्याः इति अहं न जाने भाग्यश्री भगिन्याः एव स्याद् वा अन्यस्याः वा पृच्छति इति शब्दस्य लृट्लकारे किमपि अन्यः विचारः आगतः इति परन्तु दृष्टवान् अहं परन्तु विस्मृतवान् तावत् तद् प्रक्षति इत्येव भवति धातुरूपनन्दिन्यां तथैव दत्तः अस्ति पृच्छति इति नास्ति महोदय तत्र अन्यत् किमपि आसीत् पृच्छति नासीत् त्यजति परित्यजति इत्यत्र त्यक्षति इत्येव भवति त्यक्षति तद्रूपं तद् त्यजिष्यति इति न भवति तस्य रूपं त्यक्षति इत्येव भवति अस्तु अस्तु महोदय त्यक्ष्यति इति किल तत्र यकारः अपि अस्ति त्यक्षति सत्यं त्यक्ष्यति तत्र यकारः अपि भवेत् अत्र त्यकारः अपि भवेत् अहं न दृष्टवान् तत् क्षम्यताम् त्यक्ष्यति अस्तु भवती जानाति किल तत् पुनः कुतः अथवा त्यक्षति इति भवति तत् त्यजिष्यति इति न भवति धातु कुसुमाकरे तथा दत्तं त्यजिष्यति इति सत्यं सत्यं तथा क्वचित् एवं रूपाणि भिन्नभिन्नानि भवन्ति परन्तु अस्माकं अक्षरस्य धातुरूपनन्दिन्याः अनुगुणेन तद् त्यक्षति इत्येव भवति अस्तु भवतु अत्र गच्छत्सु इति शब्दः अस्ति अस्तु गच्छत्सु इति शब्दः अस्ति तस्यापि रूपं कृपया विचिन्त्य आगच्छन्तु अग्रिमकक्षायां पुनः मिलामः यतोहि पुनः अधिकं समयं स्वीकुर्यात् इति भीतिः मम अतः कष्टां दशाम् आपन्नः अपि वयम् अद्य शीघ्रमेव कक्षायाः समाप्तिं कुर्मः अत्र यस्य कस्यापि वा सन्देहश्चेत् कृपया पृच्छन्तु नो चेत् विरमितुं शक्नुमः अस्तु तर्हि प्रश्नाः न सन्ति चेत् शान्तिमन्त्रं कृत्वा विरमामः